ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै ॐ नमः शिवाय। ॐ ॐ ॐ श्रीगुरुभ्यो नमः। मुगिलिचर्ल वेणुगोपाल दत्तात्रेय नमः। ॐ श्रां हं जां ऐं ॐ श्रां दों स्रं गं ॐ नमः शिवाय वेणुदत्तात्रेय नमः। ॐ ऐं द्रौं ब्रूं श्रीं वेणुदत्तलक्ष्मीदेव्यै नमः। ॐ ह्रीं ह्रौं ह्रीं ह्रौं विष्णुशक्तये नमः। ॐ श्रीं रां रामाय नमः। ॐ श्रीं श्रियै नमः। रामभद्रमये श्वासारोगवीर्नुपोत्तमबोधशास्यान्तकास्माकं रक्षां देहि श्रियं च ते। श्रीराम जय राम जय जय राम। श्रीराम जय राम जय जय राम। श्रीराम जय राम जय जय राम। ॐ श्रीमात्रे नमः। ॐ श्रीललितादेव्यै नमः। श्रीललितोपनिषत् श्रीललिता त्रिपुरसुन्दर्यै नमः। ॐ परमकारणभूता शक्तिः केन नवचक्ररूपो देहः नवचक्रशक्तिमयं श्रीचक्रं वाराही पितृरूपा कुरुकुल्ला बलिदेवता माता पुरुषार्धासागराः देहो नवरत्ने द्वीपः आधार नवकमुद्राः शक्तयः त्वगादिसप्तधातुभिरनेकैः संयुक्ता संकल्पा कल्पतरवः तेजः कल्पकोद्यानं रसनया भासमाना मधुराम्लतिक्तकटुकषाय लवणरसोह्रड्रसोः क्रियाशक्तिः पीठं कुण्डलिनी ज्ञानशक्तिरहमिच्छाशक्तिः महात्रिपुरसुन्दरी ज्ञाता होता ज्ञानमध्यं ज्ञेयं हविः ज्ञातृज्ञानज्ञेयानां नमो भेदभावनं श्रीचक्रपूजनं नियतिसहितशृङ्गारादयो नवरसो अणिमोदयः कामलुक्रोधलोभमोहमदमात्सर्य पुण्यपाप पापमया ब्रह्मादयो अष्टशक्तयः आधारनवकमुद्राशक्तयः पृथ्व्यप्तेजो वाज्याकाशश्रोत्रत्वचक्षु जिह्वा प्राणवाक्पाणिपादपायूपस्थ मनोविकारा षोडशशक्तयः वचनादान गमन विसर्गानन्दादानोपादानोपेक्षा। बुद्धयो अनङ्गकुसुमादिशक्तयोस्थौ अलम्बुषा कुहु विश्वोदरी वरुणा हस्ति जिह्वा यशस्विनी गान्धारी पूषा सरस्वती क्रीडा सुषुम्ना चेति चतुर्दश नाडयः सर्वसंक्षोभिण्यादिचतुर्दशारदेवताः प्राणापानव्यानोदानसमाननागकूर्मकृकलदेवदत्तधनञ्जयो दशवायवः सर्वसिद्धिप्रदादि बहिर्दशारदेवताः एतद्वायुदशकसंसर्गोपाधिभेदेन रेचकपूरकपोषकदाहकाल्पावकामृतमिति प्राणः सङ्ख्यत्वेन पञ्चविधोऽस्ति। जठराग्नि मनुष्याणां मोहको भक्ष्यभोज्यलेह्यचोष्यात्मकं चतुर्विधमानं पाचयति तथा काशवान् सकला सर्वज्ञत्वाद्यन्तर्दशारदेवताः शीतोष्णसुखदुःखेच्छा सत्त्वरजस्तमो गुणादय वसिन्यादिशक्तयोस्थौ शब्दस्पर्शरूपरसगन्धाः पञ्चतन्मात्राः पञ्चपुष्पबाणा मन इक्षुधनुर्वल्यो बाणो रागः पाशोद्वेषोऽङ्कुशः अव्यक्तमहत्तत्त्वाहङ्कारकामेश्वरी वज्रेश्वरी भगमालिन्योऽन्तस्त्रि। त्रिकोणाग्रदेवताः पञ्चदशतिथिरूपेण कालस्य परिणामावलोकन पञ्चदशनित्याः शुद्धानुरूपादिदेवताः निरुपाधिसार्वदेवकामेश्वरी सदानन्दपूर्णा आत्मैक्यरूपललिता कामेश्वरी सदानन्दगणपूर्णा स्वात्मैक्यरूपा देवता ललितामिति साहित्यकरणं सत्वं कर्तव्यमकर्तव्यमिति भावनामुक्ता उपचाराः अहं त्वमस्ति नास्ति कर्तव्या कर्तव्यमुपासितव्यानुपासितव्यमिति विकल्पना मनोविलापनं होमः बाह्याभ्यन्तरकरणानां रूपग्रहणयोग्यता स्थित्यावाहनं तस्य बाह्याभ्यन्तरकरणानामेकरूपविषयग्रहणमासनं रक्तशुक्लपदैकीकरणं सपाद्यम् उज्ज्वल दामोदरानन्दानन्दनमध्यां स्वच्छास्वतः शक्तिरित्याचमनं चिच्छन्द्रमयी स्मरणं स्नानं चिदग्निस्वरूपपरमानन्दशक्तिस्मरणं वस्त्रं प्रत्येकं सप्तविंशतिधा भिन्नत्वेन इच्छाक्रियात्मकब्रह्मग्रन्थिमयी सतन्तु ब्रह्मनाडी ब्रह्मसूत्रं सव्यातिरिक्तवस्त्रं सङ्गरहितं स्मरणं विभूषणं स्वच्छन्दपरिपूर्णस्मरणं गन्धः समस्तविषयाणां मनः स्थैर्येणानुसन्धानं कुसुमं तेषामेव सर्वदा स्वीकरणं भूधूपः पवनाच्छिन्नोद्ज्वाला सच्चिदाह्लादाकाशदेहो दीपः समस्तयातायातवर्जनं नैवेद्यम् अवस्थात्रयैकीकरणं ताम्बूलं मूलाधारा ब्रह्मरन्ध्रपर्यन्तं ब्रह्मरन्ध्रादामूलाधारपर्यन्तं गतागतरूपेण प्रादक्षिण्यं तुरीयावस्थानं संस्कारदेहशून्यं प्रमादितावतिमज्जनं बलिहरणं सत्त्वमस्ति कर्तव्यमकर्तव्यमौदासीन्यमात्मविलापनं होमः भावनाविषयाणाम् अभेदभावनात् परतर्पणं स्वयं तत्पादुकानिमज्जनं परिपूर्णध्यानम् एवं मूर्तित्रयं भावनया युक्तो मुक्तो भवति तस्य देवतात्मैक्यसिद्धिस्थितिकार्याण्यप्रयत्नेन सिद्ध्यन्ति स एव शिवयोगीति कथ्यते इति श्रीललितोपनिषत् सम्पूर्णम्। ॐ श्रीललितादेव्यै नमः। अथ बालोपनिषत्। ॐ बालादेवतायै नमः। बालात्रिपुरसुन्दरीदेवतायै नमः। बालायै नमः। बालोपनिषत्। ऐं नमः श्री बालायै। श्रीं बालोपनिषदं व्याख्या स्वास्यामः। शृणु प्रिये चक्रचक्रस्था महात्मा महागुह्या गुह्यतरा श्रेष्ठातिश्रेष्ठा भव्या भव्यतरा त्रिगुणागा त्रिगुणातीता गुणस्वरूपा ओंकारमध्यस्था रेचकपूरककुम्भस्वरूपा अष्टाङ्गरूपा चतुर्दशभुवनमालिनी चतुर्दशभुवनेश्वरी चतुर्वेदवेदाङ्गपारगा साङ्ख्या साङ्ख्यस्वरूपा शान्ता शाक्तप्रिया शाक्तधर्मपरायणा सर्वभद्रा विभद्रा सुभद्रा भद्रभद्रान्तर्गता वीरभद्रावतारिणी शून्या शून्यतरा शून्यप्रभावा शून्यालया शून्यज्ञानप्रदा शून्यातीता शूलहस्ता महासुन्दरी सुरासुरारी विध्वंसिनी सूकरानना सुभगा सुभदा सुशुभा शस्त्रास्त्रधारिणी परा प्रासादं वामाङ्ग परमेश्वरी परा परा परमात्मा पापघ्ना पंचेन्द्रियालया परब्रह्मावतारा पद्महस्ता पाञ्चजन्या पुण्डरीकाक्षा पशुपाशहारिणी। पशुपपूज्य पाखण्डध्वंसिनी पवनेशी पवनस्वरूप पद्यपद्यमयी पद्यज्ञानप्रदात्री पुस्तहस्त पक्वबिम्बफलप्रभा प्रेतासन प्रजापाली प्रपञ्चहारिणी पृथिवीरूप पीताम्बरा पिशाचगणसेविता पितृवनस्थ हंसस्वरूप परमहंसी ऐङ्कारबीज वाग्भवस्थ वाग्भवबीजोद्योगिनी वाग्भवेशी वाग्भवबीजमालिनी यः एवं वेद स वेदवित्। बालोपनिषदं यः पठति यः शृणोति तस्याघं सर्वं नश्यति चतुर्वर्गबलं प्राप्नोति लयज्ञानं भवति ज्योतिर्मये प्रलीयते षट्कर्म विद्या सिद्ध्यति मनोरथं पूरयति सर्वारिष्टं नाशयति धनं येधति आयुर्वृद्धिर्भवति निर्वाणपदं गच्छति महाजनत्वं प्राप्नोति सर्वशास्त्रं ज्ञापयति बहुतरसिद्धिं नयति दाकिन्यादि सर्वं पलायति ओंकारे प्रमीलति इति अथर्ववेदीया श्री बालोपनिषत् संपूर्णं। लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु। ओम शांति शांति शांति। स्वस्ति।